मूकपञ्चशती कटाक्षशतकं 91 to 101। जागर्ति देवी करुणाशुकसुन्दरी ते ताटङ्करत्नरुचिदाडिम खण्डशोणीं कामाक्षि निर्भरकटाक्ष मरीचिपुञ्ज माहेन्द्रनीलमणिपञ्जरमध्यभागे कामाक्षि सत्कुवलयस्य सगोत्रभावात् आक्रामति श्रुतिमसौ तव दृष्टिपातः किं च स्फुटं कुटिलतां प्रकटीकरोति भ्रूवल्लरी परिचितस्य फलं किमेतत् येषा तवाक्षि सुषमा विषमायुधस्य नारा च वर्षलहरी नगराजकन्यीं शङ्के करोति शतधा हृदि धैर्यमुद्रां श्रीकामकोटियदसौ शिशिरांशुमौलेः बाणेन पुष्पधनुषः परिकल्प्यमान त्राणेन भक्तमनसां करुणाकरेण कोणेन कोमलदृशः तव कामकोटी शोणेन शोषय शिवे मम शोकसिन्धुम् मारदृहामुकुटसीबलिलाल्यमाने मन्दाकिनी पयसि ते कुटिलं चरिष्णुः कामाक्षि कोपरभसात् बलमानमीनं सन्देहमङ्कुरयति प्रणमक्षिपातः कामाक्षि संबलितमौक्तिककुण्डलांशो चञ्चत्सि तच्छ्रवणचामर चातुरीकः स्तम्भे निरन्तरमपाङ्गमये भवत्यां बद्धच्चकास्ति मकरध्वज मत्तहस्ती यावत् कटाक्षरजनी समयागमस्ते कामाक्षि तावदचिरान्नमतां नराणाम् आविर्भवत्यमृत दीधिति बिम्बमम्बं संविन्मयं हृदय पूर्वगिरीन्द्रशृङ्गे कामाक्षि कल्पविटपीव भवत् कटाक्षः दित्सु समस्तविभवं नमतां नराणां भृङ्कस्य नीलनलिनस्य च कान्तिसम्पत् सर्वस्वमेव हरतीति परं विचित्रम् अत्यन्तशीतलम् अनर्गल कर्मपाकं काकोलहारिसुलभं सुमनोभिरेतत् पीयूषमेव तव वीक्षणमम्ब किं तु कामाक्षि नीलम् इदमित्ययमेव भेदः अज्ञातभक्तिरसम् अप्रसरत् विवेकम् अत्यन्तगर्वम् अनधीत समस्तशास्त्रम् अप्राप्तसत्यम् असमीपगतं च मुक्तेः कामाक्षि मामवतु ते करुणाकटाक्षः पातेन लोचनरुचेः तव कामकोटी पोतेन पातकं पयोधि पयातुराणां पूतेन तेन नवकाञ्चन कुण्डलांशुं वीतेन शीतलय भूधर कन्यके माम्।